हरि ओम श्री गुरुभ्यो नमः महापेरियवा शरणम् सुंदरकांडम प्रथम सर्गः समुद्र लंघनम वर्सेस 71-80 वेकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलो विकिरन्निवरोदसि मेरुमंदर संकाशान उद्धतान समहार्णवे अत्यक्रामन महावेग तरंगान गणयन्निव तस्य वेग समुद्धूतं जलं सजलदं तदा अंबरस्थं विबभ्राज शारदा भ्रमिवाततम् तिमिनक्रजशाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणाम् प्लवमानं समीक्ष्याथ भुजङ्गासागरालयाः व्योम्नितं कपिशार्दूलं सुपर्णैति मेनिरे दशयोजन विस्तीर्णा त्रिंशद्योजनमायता छायावानरसिंहस्य जले चारुतरा भवत् श्वेताभ्रघनराजीव वायुपुत्र त्रानुगामिनी तस्य सा शुशुभे छाया विततालवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा